श्री गणेशाय नमः। अथ सूर्य वरद स्तोत्रम्। सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमा जनः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽंसश्च जीमूतो जीवनारिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधात्रिनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुः आदिदेवोदितेसुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमा जनः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च। क्षपायामस्तथा क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंसश्च जीमूतो जीवनारिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधात्रिनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुः आदिदेवोदितेसुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंसश्च जीमूतो जीवनारिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधात्रिनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुः आदिदेवोदितेसुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽंसश्च जीमूतो जीवनारिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधात्रिनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुः आदिदेवोदिते सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तथा क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंसश्च जीमूतो जीवनारिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधात्रिनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुः आदिदेवोदिते सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमा जनः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तथा क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंसश्च जीमूतो जीवनारिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधात्रिनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुः। आदिदेवोदिते सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमा जनः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंसश्च जीमूतो जीवनारिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधात्रिनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुः आदिदेवोदिते सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमा जनः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जागरश्चाग्निः। रेन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तथा क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंसश्च जीमूतो जीवनारिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधात्रिनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुः आदिदेवोदितेसुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमा जनः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जागरश्चाग्निः रेन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तथा क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽंसश्च जीमूतो जीवनारिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधात्रिनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुः आदिदेवोदितेसुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमा जनः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोऽसश्च जीमूतो जीवनारिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधात्रिनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुः आदिदेवोदितेसुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमा जनः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च छपायामस्तथा क्षणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽंसश्च जीमूतो जीवनारिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधात्रिनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुः आदिदेवोऽदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः।